विघ्नेव पञ्चानन विघ्नातुङ्गगिरिपभेदनपवी विघ्नाम्बुदेरदानवो विघ्नाघो भवन प्रदण्ड भवन विघ्नेश्वरो पातु माम्। गणपति गणपते नमो नमः। गणपते मन्त्रपुष्पाञ्जलिं समर्पयामि, नमस्करोमि तथा शङ्खं रथाङ्गं गदा लम्बोदरं सदाब्जनिलयं कान्त्या जगन्मोहनम् आबद्धाङ्गधारकुण्डलमः मौळीस्फुरद्वधरं वन्दे मन्द्रैः स्तुतम्। नमो भगवते वासुदेवाय, नमो नारायणाय। मनसा विचिन्त्य मन्त्रपुष्पाञ्जलिं समर्पयामि, नमस्करोमि। कं रुद्रं मनसा विचिन्त्य ॐ शान्तं पद्मासनस्थं सधरमुकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमपि करं दक्षिणाङ्गे वहन्तं नागपाशं च घण्टां डमरुकसहितं शङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। साम्ब सदाशिव रुद्राय महादेवाय मनसा विचिन्त्य मन्त्रपुष्पाञ्जलिं करोमि। तथा अम्बिका मनसा विचिन्त्य प्रातः यस्या कुमारी कुमुदकलिकया जप्यमाला जपन्ति अयं सुरेशममलं लोकैकवित्तं सुरम् इन्द्रादित्यनराधिपं सुरगुरुं त्रैलोक्यचूडामणि ब्रह्मा विष्णु समर्पयामि, नमस्करोमि। ॐ तदेवाग्निदादित्य तद्वायु तच्चन्द्रमा तदेव शुक्रतमा तदात्म सर्वं दीपाग्ने नमः। दीपाग्निमावाहयामि। दीपाग्ने यत्रागच्छ यवशेष्टाधिष्ठानमापान संस्थापन सन्निधान संरोहण सबलीकरण अवगुण्ठन धेनु मुद्रां च महामुद्रां प्रमुद्रां दीपस्थदेवताय सुगन्धो नमः। दीपस्थदेवताय पुष्पाणि वसत। दीपस्थदेवताय धूप स्वाहा। दीपस्थदेवताय दीप स्वाहा। धूपदीपान्ते आचमन्यं सुधाम् नैवेद्य संस्कार अभीक्षणं प्रोक्षणं देवतान्नं चाकुण्ठनं धेनुमुद्रयामृत महामुद्रां द्रव्यसत्यं धर्माय नमः, ज्ञानाय नमः, वैराग्याय नमः, सृजाय नमः, ब्रह्मणे नमः, महालक्ष्मी नमः। हस्ते पुष्पा ध्याय सर्वगुणप्रशान्तये स्मृते सकलकल्याणं भाजनं प्रजाते पुरुषोत्तमजं नित्यं व्रजामि। शरणं हरे शङ्खचक्रगदा विष्णु अद्य पुण्यानि विशेष प्रदेशे मासानां मासे आषाढमासे कृष्णपक्षे द्वितीयायां तिथौ हिन्दोवासरे श्रवणनामधे नक्षत्रे मकरासु चन्द्रमसि मिथुनराशुस्थ श्रीभास्करे एवं यथास्थानावस्थितेषु भौमादिग्रह जोगलग्नकर्ण मुहूर्तकालांशिकेषु एवं विधिविशेषण विशिष्टायां पुण्यायां स्वप्नेथो नागस्य गोत्रोत्पन्नः श्रीमान् दुष्मन्तकुमारदासस्य स्वधर्मपत्न्या गायत्रीदास्या सहकरिष्यमाणावयोः कुमारस्य दिव्यांशुशेखरनामधेयस्य तस्य जन्मजातके जे जे दुस्थाना ग्रहाः सन्ति स्व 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 शुभफल निवृत्तिपूर्वक शुभफल प्राप्त्यार्थं करिष्यमाण मा जन्मदिवसस्य सत्यनारायणस्य पारकरुणा प्राप्त्यार्थं तस्य शरीरे सर्वरोग।